श्री सुवर्चला अष्टोत्तरशतनामावली। ॐ सुवर्चलायै नमः। ॐ आञ्जनेयसत्यै नमः। ॐ लक्ष्म्यै नमः। ॐ सूर्यपुत्र्यै नमः। ॐ निष्कळङ्कायै नमः। ॐ शक्त्यै नमः। ॐ नित्यायै नमः। ॐ निर्मलायै नमः। ॐ स्थिरायै नमः। ॐ सरस्वत्यै नमः। ॐ निरञ्जनायै नमः। ॐ शाश्वतायै नमः। ॐ निर्मलहृदयायै नमः। ॐ सकलहृदयायै नमः। ॐ सकलविद्याप्रदायिन्यै नमः। ॐ अमृतप्रदायिन्यै नमः। ॐ किष्किन्धापुरवासिन्यै नमः। ॐ आञ्जनेयवक्षस्थलवासिन्यै नमः। ॐ सकलमनोरथवाञ्छितपूरण्यै नमः। ॐ अञ्जनाप्रियायै नमः। ॐ पतिसेवानिरन्तरायै नमः। ॐ रत्नकिरीटायै नमः। ॐ जरामरणवर्जितायै नमः। ॐ कामदायै नमः। ॐ सर्वशक्तिमुक्तिफलदायै नमः। ॐ भक्ताभीष्टदायै नमः। ॐ सकलविद्याप्रवीणायै नमः। ॐ महानन्दायै नमः। ॐ संसारभयनाशिन्यै नमः। ॐ परमकलायै नमः। ॐ नित्यकल्याण्यै नमः। ॐ श्वेतवाहनपुत्रिकायै नमः। ॐ धनधान्य अक्षयायै नमः। ॐ वंशवृद्धिकरायै नमः। ॐ दिव्यपीताम्बरधरायै नमः। ॐ मृत्युभयनाशिन्यै नमः। ॐ नित्यानन्दायै नमः। ॐ छायापुत्रिकायै नमः। ॐ कनकसुवर्चलायै नमः। ॐ श्रीरामभक्ताग्रगण्यायै नमः। ॐ निर्मलहृदयायै नमः। ॐ सर्वकार्यसाधनायै नमः। ॐ पतिसेवाधुरन्धरायै नमः। ॐ त्रैलोक्यसुन्दर्यै नमः। ॐ वंशवृद्धिकरायै नमः। ॐ सकलपापहरायै नमः। ॐ कामरूपिण्यै नमः। ॐ वंशोद्धारिकायै नमः। ॐ शङ्खचक्रहस्तायै नमः। ॐ पद्मशोभितायै नमः। ॐ पद्मगर्भायै नमः। ॐ सर्वदुष्टग्रहनाशिन्यै नमः। ॐ आनन्दायै नमः। ॐ विचित्ररत्नमकुटायै नमः। ॐ आदित्यवर्णायै नमः। ॐ दुःस्वप्नदोषहरायै नमः। ॐ कलातीतायै नमः। ॐ शोकनाशिन्यै नमः। ॐ पुत्रपौत्रदायिकायै नमः। ॐ सङ्कल्पसिद्धिदायै नमः। ॐ महाज्वालायै नमः। ॐ धर्मार्थमोक्षदायिन्यै नमः। ॐ निर्मलहृदयायै नमः। ॐ सर्वभूतवशीकरायै नमः। ॐ नित्यायै नमः। ॐ धर्माधर्मपरिपालनायै नमः। ॐ वायुनन्दनसत्यै नमः। ॐ महाबलशालिन्यै नमः। ॐ सत्यसन्धायै नमः। ॐ सत्यव्रतायै नमः। ॐ विज्ञानस्वरूपिण्यै नमः। ॐ ललितायै नमः। ॐ शान्तिदायिन्यै नमः। ॐ शान्तस्वरूपिण्यै नमः। ॐ लक्ष्मीशक्तिवरदायै नमः। ॐ अकालमृत्युहरायै नमः। ॐ सत्यदेवतायै नमः। ॐ ऐश्वर्यप्रदायै नमः। ॐ हेमभूषणभूषितायै नमः। ॐ सकलमनोवाञ्छितायै नमः। ॐ कनकवर्णायै नमः। ॐ धर्मपरिवर्तनायै नमः। ॐ मोक्षप्रदायिन्यै नमः। ॐ कामरूपिण्यै नमः। ॐ धर्मशीलायै नमः। ॐ गानविशारदायै नमः। ॐ वीणावादनसंसेवितायै नमः। ॐ वंशोद्धारकायै नमः। ॐ आञ्जनेयप्रियायै नमः। ॐ विशालनेत्रायै नमः। ॐ वज्रविग्रहायै नमः। ॐ विशालवक्षस्थलायै नमः। ॐ धर्मपरिपालनायै नमः। ॐ प्रत्यक्षदेवतायै नमः। ॐ जनानन्दकरायै नमः। ॐ संसारार्णवतारिण्यै नमः। ॐ हंसतूलिकाशयनायै नमः। ॐ गन्धमादनवासिन्यै नमः। ॐ नित्यायै नमः। ॐ ब्रह्मचारिण्यै नमः। ॐ भूतान्तरात्मने नमः। ॐ कामरूपिण्यै नमः। ॐ कामचारिण्यै नमः। ॐ सर्वकार्यसाधनायै नमः। ॐ रामभक्तायै नमः। ॐ शक्तिरूपिण्यै नमः। ॐ भुक्तिमुक्तिफलदायै नमः। ॐ रामपादसेवाधुरन्धरायै नमः। इति श्री सुवर्चलाष्टोत्तरशतनामावली।